नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः शक्रेण संयति कतोऽपि बेलिर्महात्मा शुक्रेण जीवितदनुक्रतुवर्धितोष्मा विक्रान्तिमान् भयनिलीनसुरां त्रियोगी चक्रेवशे स तव चक्रमुहादभीद पुत्रार्तिदर्शनवशाददिर्विषण्ण तम् काश्यपम् निजपदिम् शरणम् प्रपन्न त्वल्पूजनम् तदुदिदम् हि पयोव्रताख्यम् सा द्वादशाहमदर त्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमदेरमुष्य श्यामच्चतुर्भुजव स्वयमाविरासि नम्राम् जदामिगपवर्तनयो भवेयम् गोप्यम् मदीक्षणमिति प्रलवन्नयासि त्वम् गाश्यभेदवसि सन्निधल् तदानीम् प्राप्तोऽसि गर्भमदिदे प्रणुदो विधात्रा प्रासूदजप्रगडवैष्णवदिव्यरूपम् सा द्वादशी श्रवणपुण्यदिने भवन्तम् पुण्याश्रमम् तमभिवर्षति पुष्पवर्षै हर्षाकुले सुरगुले कृतदूर्यघोषे विध्वाञ्जलि जय जये, जये दिमुदप्रतिभ्यां त्वं दक्षिणे पडुदमं वडुरूपमाधा तावत्प्रजापतिमुखैरुपनीयमौञ्जिदण्डादिनाक्षवलयादिभिरत्यमाना देदीप्यमान बहुरीशकृताग्निकार्यत्वम् प्रास्थिथा बलिगृहं प्रकृताश्वमेधम् गात्रेण भाविमहिमोचिदगौरवम् प्राग् व्यावृण्णुदेवधरणिम् चलयन्नयासि छत्रं परोष्मदिरणार्थमिवा दण्डं च दानवजने शिवसन्निधातु तां नर्मदोत्तरदडेहयमेधशाला आसे दुषित्वयिरुजातवरुधनेत्रे भास्वाम् किमेष अनीदमाशु भृगुभिर्मकसाभिभूतै त्वां गम्यरूपमसुरपुलका वृदाङ्गा भक्त्या